यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः। यस्य देवे परा भक्तिर् यथा देवे तथा गुरौ तस्यैते कथिताः यर्थाः प्रकाशन्ते महात्मनः।